श्रीमान वेंकटनाथार्य कविदार की केसरी जवर्जो मे सन्नीतत्ता सदा हृदय श्रीमत्सजन मिश्रेभ्यो धीमहे यदुत्तयत्रये कंठे यान्ति मंगल सूत्रताम् श्रीमस्तशेखरः सन्तनोतु मयि सन्ततम् हरिः त्वमाभ्यधिगमभ्यधत्तयम् देवमोपनिषदि सरस्वती श्रीमस्तशेखरः सन्तनोतु मयि सन्ततम् हरिः त्वमाभ्यधिगमभ्यधत्तयम् देवमोपनिषदि सरस्वती जन्निधिमपारमर्थिनाम् अर्थितार्थपरिदानदीक्षितम् सर्वभूतसुहृदम् दयानिधिम् देवराजमधिराजमाश्रये जन्निधिमपारमर्थिनाम् अर्थितार्थपरिदानदीक्षितम् सर्वभूतसुहृदम् दयानिधिम् देवराजमधिराजमाश्रये इन्द्रियपदादिकम् महः योगिनामपि सुदूरगन्धियः अप्यनुश्रवशिरस्सु दुर्ग्रहम् प्रादुरस्तिकरिशीलमस्तके श्रुतिमदल्लिकामये येन पल्लवितविश्वशाखया सुश्रिया करिचिरेरनुक्रियाम् वष्टिमृष्टवरदम् तमाश्रये परोक्षमुपदेशतस्रजी नेति नेति परपर्युदासतः भक्तियुत्तमपरोक्षमीक्षयति एष तम् करिगिरिम् समाश्रये इति निर्णयम् त्रयी भागधेयरहितेषु नो दिशेत् हस्तिदामनिन निर्णयेतकः देवराजमयमीश्वरस्थिति अभिनिविष्टचेतसा निर्विशेष सविशेषताश्रयम् संशयम् करिगीर्नुदत्यसो तुङ्गमङ्गलगुणास्पदेहरौ न्यायतर्कमुनिमुख्यभागैः शोधितैः केकलया हलो केकल शक्नादा சரி அடுத்த நியாயதர்க்க முனிமுக்கிய பாஷிதைஹ சோதிதே சக கதஞ்சன த்ரயே யோசஜே தனி மனம் ஹசோ ஜனான ஹஸ்திதாம சகலம் ஜனம் ஸ்வயம் மகதசீம பூமகம் கிஞ்சிதஸ்தி கில வஸ்து நிஸ்துலம் நித்யகோஷயதிதம் ததக்ரதஹ தத்யமேவ கரிதாம் நிதிருஷ்யதே நயத்ரமாந்தரைஹ தத்ரமாணமிதி ஏஹி மே நிரே ते किल मानताम् गता हस्तिनाद्य परवस्तुनि त्रयी लोके गुणिषि मतम् मङ्गलपदम् विपर्यस्तम् हस्ति क्षितिसर्वते तत्त्वै पुनः गुणा स्वज्ञान प्रभृतय उत त्वद्गततया सुभीभूयम् याता इति हि निर्णयिष्म श्रुतिवशात् साभासम् नित्यम् निरवधि निरम्भो निरुपमाम् सदा शान्तम् शुद्धम् प्रतिभटमवद्यस्य सततम् परम् ब्रह्माम्नातुम् श्रुतिशिरसि यत्तत्प्रदते परम् रूपम् साक्षात्तदिदमपदम् वाङ्मनसयोः अनन्तात्मानुभवज महानन्दमहिम प्रसक्तस्तु स्तैमित्यानुवृतवितरङ्गार्णवदशम् परम् यत्ते रूपम् स्वसदृशदरिद्रम् वरदत् त्रयीरिस्त्रक्षन्ति परनिरसने श्राम्यति परम् तुम न श्रोतुम न मनिमथोपाशिषित न द्रष्टुम स्पृष्टुम तदनु न भोक्त हि सुसकम परम यद्वस्तोक्त ननुवरद साक्षात् तदसि भोः कथम विश्वस्मै त्वं करिगिरिपुरस्तिष्ठसैह विज्ञानम बलमदुलमैश्वर्यमखिलम् विमर्यादम वीर्यम वरद परमाशक्तिरपि च तेजश्चेति प्रवरगुणशक्यम् प्रथमजम् गुणानाम् निःसीम्नाम् गणन विगुणानाम् प्रसमभूः विश्वेते प्रथमतरमूर्ति समभौ ततस्तिस्रश्रेषान्तिर्बलीर् हि त्रिभुरभुः यदस्त्राजातैषान्त्रैव त्वगणितमहामङ्गलगुणः यम् हि वै स्थितिरथकिलेच्छाभिहृतजे विभूतीनाम् मध्ये सुरनरतिरश्चामवतरन् तदातीयस्तेषामिति तु विभवाख्यामपि भजन् करीशत्वम् पूर्णो वरगुणगणैस्तां स्थगयसि परो वा व्यूहो वा विभव उतमार्चावतरणः भवन्वान्तनियामी वरवरदयो यो भवसि वै सत्त्वम् सन्नैषन् वरगुणगणान् बिभ्रदखिलान् भजद्भ्यो भास्येवम् सततमितरेभ्यस्तितरथ दयाख्यान्त्योदार्यम् रजिमसमता सौहृदधृते प्रसादप्रेमाज्ञाश्रितसुलभताद्यावरगुणाः
तथा सौंदर्यस्तव वरदराजोत्तम गुणा विषयमानो संख्या प्रणत जन भोगं प्रसवते ज्ञाधीनत्वं तव किल जगुरु वैदिक किरः पराधीनं त्वां तु प्रणत परतन्त्रं मनुमहे उपालम्भोऽयम्भो श्रयति बत सार्वज्ञमपि ते यतो दोषं भक्त्वेषु ह्यवरद नैवाकलयसि पादवदने क्षणशब्दैः अम्बुजान्यपदिशन्वरद त्वम् बाहुभिस्त्वति विशालतमालान् आञ्जनं करिगिरेरसिशृङ्गम् ुजमुन्न समायते कर्णपाश परिकर्म सदंसम् आयताक्षमभिजातकपोलम् पारणीयति गनिममञ्जनपुञ्ज श्यामकुन्तलमनन्तशयम् त्वा जपाणि पदमम्बुजनेत्रम् नेत्रसाद्गुरुगणेश सदा मे मेघनिममञ्जनपुञ्ज श्यामकुन्तलमनन्तशयम् त्वा जपानि पदमम्बुजनेत्रम् नेत्रसाद्गुरुकरीश सदा मे सदृक्तनिपिवासति जिह्वा विह्वलाश्रवणवत्परवृत्त नासिका त्वयि करीश तथेति प्राप्नुयाम् कथमिमाम् सुवितवस्थाम् अधिराज्यमधिकम् भुवनानाम् ईशतेऽपि शुनयन् किल मौलिः तूलिकामणिसहस्रमरीचेः हस्तिभूषण भवत्युदयाद्रिः भक्तजनानिति ऊर्ध्वताश्रयेण सूचितशक्तिम् ऊर्ध्वपुण्डतिलकम् बहुमानात् किम् बभर्षि वरदस्व ललाटे निजा तव करीश किमेषा कर्णभूषणमुताम् स विभूषा हंसलम् व्यमलकभूषणमाहो मानसस्य मम वा परिकर्म विटपानभितो या पुष्पसम्पदुदीयात् करिनाथा ताम् विडम्बयति तावकबाहुषु आततातु कटकाङ्गदलक्ष्मीः आनलभे निलसिन्धो प्रोक्तिक्षणदशाङ्गमितो दे वक्षसि स्फुरितमोक्तिकहारे कौस्तुभश्च कमला च करीश इति भृतो यदि नाम उपत्यका वरद हेममयी स्यात् तादृशी तव विभाति लक्ष्मीः आम्बरीपत विडम्बित विद्युत् अभाव्या द्रवेस्तमिश्रा वरदाच्छत्री तन्निशामयामः गमिता तव वक्त्रचित्रभावनोत्तलेतमिश्रा चोरविवक्षयोस्थितिर्या विषमी भावनिरासदाष्टमीति उपमानच सम्पदे हि सेन्दोः वरदा बोधवतो लक्ष्म्या लकालिचिकीर्षया किलात्ता सुपरीशिक्षिषया ललाटभट्टे उमशीनि कशीकृता ब्रूते वरदश्चादकृतत्वतस्त्वनैवम् तमसश्च दृशश्च शब्दरूप ग्रहणे तेन हि जीववत्यवस्था उपयोरखिलक्षणक्षमत्वात् वरदात श्रवणाश्रजे दृशूते करुणारसपाहि विवीक्षणोर्मेः वरद प्रेममय प्रवाहभाजः सेतुः विभवम् विवृणोति विसृणीते रुचमाविष्कृते कृपामपारा अभिवर्षति हर्षमार्द्रभावम् तनुते ते वरदेश दृष्टिपातः अरुणाधरवल्लवेलसन्ते वरदासो द्विजचन्द्रचन्द्रिका ते अतिविद्रुममस्तनिस्तु लाली रुचमाविष्कृते हि पुष्कराक्ष ऋतनिर्झरिका विनिष्पतन्ते तव वक्षस्थलभूतले विशीर्णा वरद प्रबिभर्ति हारलक्ष्मी अपि मुक्तावलिका नदीव तज्जा परिमण्डितरासमण्डलाभिः वरदाघ्रासमभीष्टगोपिकाभिः अनुवर्तितनातन प्रकर्ष प्रहर्षात् इव फुल्लि कपोलयोर्युगम् ते मुन्नसमायता क्षमुज्यते स्मितदन्तम् रुचिराधरम् नतभ्र लसदम् स विलम्बिकर्णपाशम् मयिते निश्चलमस्तु हस्तिनाथ पद्माजा प्रणयरसात् समासजन् चाः स्वम् बाहुम् सुबहुमतो भुजेन तेन आम् नामान्नभवदहो दशाम् तदा त्वे कण्ठस्ते गदिगिरिनाथ कम्बुकान्तः ृतपरिणद्धयोब्धयो वा तादृश्यस्फुटमथवा दिशश्च तस्रः वरदभुजास्तवेन्दिरायाः
गोपीनामभिमतरासबन्धने वा वन्दे वामदमधिकाम् यशोदयाः सम्प्राप्तास्तवनवनीतमोषदोषाः विटपा सपल्लवाग्राः कल्लोलायव जलधे सविद्रुवाग्राः भोगेन्द्रायव च फनामनीद्धवक्त्राः भासन्ते वरदभुजास्तवारुणाग्राः बोधे स्वयमभिमन्थनम् चकर्थ क्षोणीद्रम् पुनरपि वच्च सप्तरात्रम् सप्तानाम् विवलयसि स्म कण्ठमुक्ष्णाम् अम्लानावरत तथा पिपाणयस्ते व्रजसदनाः गणेषु किन्ते गोयष्टिग्रहणवशान्नु गोपगोष्ठ्याम् आलम्बाध्ययनयसूत्रतोत्रयोर्व पाणीनाम् वरद तवारुणत्वमासीत् समुचितशक्तयस्त दैव त्वत्सेवानियमजुषस्त्वदेकभोगाः ेनामधिपतयः स्वता किमेतान् शोभार्थम् वरद विपरिणि हर्षतो वागणविधानमातृकाभूत् पक्षस्ते वरदवरेण्ययत्र नाम पत्नायामुखमत कौस्तुभश्च जातो चन्द्राक उडुनिकराजते तुहारः तदुदरमामनन्ति सन्तः स्थानम् तत्वरद कथम् नु कार्श्यमस्य माहात्म्यम् स्वत इह येषु नूनमेषाम् वृत्तिस्यान्महिमकरी न हीतरेषाम् यामृतरसवाह वेगजः स्यात् आवर्तस्तव किल पद्मनाभनाभिः तत्पद्मम् वरद विभाति कान्तिमय्याः लक्ष्म्यास्ते सकलमपुर्जुषोऽनुसत्मादर इति नाम दातवासीत् सादामा किल किण कारिणी बभूव तन्नूनम् वरद वलित्रयच्छलेन त्वन्मध्य प्रथम विभूषणी बभूव नाजग्बीजाद्धुषित वपुषि यद्वस्ति हस्ती ह जातम् तत्तादृक्षम् फलतिः फलम् त्वय्यवीक्षामहे तत् यस्मादण्डाद्धुषित उदरे तावके दाजमानम् पद्मम् पद्मानन किल फलत्यण्डषण्डानखण्डान् अज्ञे अज्ञे स्वर किल जने क्वाप्यमर्षम् विमर्षाम् विश्वाधीश कथमीति तन्निर्णयम् वर्णयामः यावक्रोशेन ऋषसमुदिता यानुपाश्रित्यतेऽपि ब्रह्माद्यास्ते वरदजनिता स्तुन्दकन्दारविन्दे उष्णम् कृष्णप्रियणिज जनेर्जय हय्यङ्गवीनाम् साम्ना भूम्ना वरदहीयाः त्वम् यशोदाकराभ्याम् बद्धो बन्धक्षपणकरणीम् ताम् किल अद्यापि मातुः प्रेम्णा गात्रावरणमुदराबन्धनाख्यम् विभर्षि तर्याख्या सरिदुरसि विस्तीर्यमध्यावरुद्धा स्थानाल्पत्वात् विषमगतिजावर्तकर्ताभनाभिः प्राप्य प्राप्त प्रथमजघनम् विस्तृता हस्तिनाथ श्रोतो भेदम् भजति भवतः पादमेशापदेशात् स्तम्भाः करिवरकराः कारभाः स्वारभाजः वेषा श्लेषा अभिमरगतः स्तम्भमुख्याः सुराख्याः साम्यम् सम्यग् वरदन दधुः सर्वमुर्वोश्चतुर्वाह्यैश्वर्यम् दधति न तथा यौवनारम्भजृम्भात् कात्रे वरदजनिता कान्तिमय्यावगाभूत् तस्या श्रोतो द्वितीयमिह यद्यादिपादप्रवादम् तस्यातो अर्ध्वभ्रमियुगमिवोद्भानुनी जानुनीते स्यादुक्ष्णोर्वा ककुतयुगलम् यौवन ऐश्वर्यनाम्नोः जातुम् करिकिरिशिरोधोमुखी भावभाजोः अङ्घ्रिद्वन्द्वाः त्वय कमलयोः दण्डकाण्डायमाने सदृष्परिशोद्भव सुखद उत्कण्टके रोमहर्षात् द्रष्टुर्दृष्टुर्वरद किमलम् लङ्घितुम् जङ्घिकेते यद्वपुषितहरम् पण्डितम् पुण्डरीकाम् यच्चाम्लानम् वरद सतदाध्यासनादासनाब्जम् आम्नायानाम् यदपि तुषितो यश्च मूर्धा शठारेः हस्त्यद्रेर्वा किमपि सुखदम् तेषु पादाब्जयोस्ते पत्यास्वद्याहङ्गुरुषु वरदः प्रान्तदः कान्तिसिन्धोः वीचीवीथी विभवमुभयीष्वम्भसो लम्भितास बिन्दम् निन्दुः प्रतिफलनचाम् सम्पदम् किम् पदम् ते छायाच्छत्मा नखविततिताम् लम्भितः शुम्भितः सन् शम्भोर्हमुखशखासंसदाङ्कश्च साङ्कः कुर्वन् सेवाम् वरद विकलो वृत्तहीनः सुवक्तः उत्पादाब्जे प्रियमुखनखच्छत्मनाश्रित्य नित्यम् सद्वृत्तोऽभूत् सतुदस गुणः पुष्कलो निष्कलङ्कः
तस्माद्ये प्रजाता सुरसरित भवत्चतुर्भ्रातस्तासु एकां धत्ते ध्रुवस्ता त्रिभुवनमपुना त्रीन् पथो भावयन्ति तत्रैकाखं व्रजन्ति शिव यति तु शिवं सा पुनः सप्तधा भूत् तास्वेकागासर्गं चकार भूषणाः न्यायुधाने प्रवरगुणगणाश्च ज्ञानशक्याः दयस्ते परमपदमसन्नान्यात्मदेहस्तथात्मा वरद सकलमेतत् संस्कृतार्थं चकर्थ ह्याप्तव्यं न तव किल किञ्चित् वरदते जगज्जन्मस्थेम प्रलय विधजो धीविलसितम् तथापि क्षोदीय सुरणरकुले श्वाश्युत जनान् समाश्लेष्टुम् पेष्टुम् ततसुख कृताम् चावतरसि हियमेकतो शभिनिवेशलेशो हरेत् महत्वभिनिवेशनम् किमुत तन्महिम्नस्त्व विसदृशे दयत्यवतदर्थ पार्थादिकम् निजम् जनमुदम् चयन् वरदतम् समाश्लेषकः भजताहम् त्वरा वरवश कालेन संशोध्यतान् आनीय स्वपदे स्वसङ्गमकृतम् सोढुम् विलम्बम् पद क्षमिणाम् वरो वरदसन् अत्रावतीर्णो भवेः किम् नाम त्वमसंशितेषु वितरन् वेषम् वृणीषेतु तान् वरभूव्यवाह तरिष्यः श्रुतिविहिताः तदुपासनार्चनाद्याः नरनपथ विदूरके सति त्वयि अभिषयतानि कृताः किल भविष्यन् अथ सहस्रमजस्रजाम् त्वयि शरण्य हिरण्य उपावहत् वरदतेन चिरम् त्वमविक्रियः विकृतिमर्भगणिर्भजनादयः अमृताब्धे ज्ञानक्रिया भजनलभ्यमलभ्यमन्यैः एते सुखेन वरदोत्तरकोत्साह पूर्वम् सदूर्वमभजन्त हिजन्तवस्त्वाम् सुवात्सल्यवशात् समुत्सुकः प्रकाममत्रावतरेर्वरप्रदा भवेस्थ तेषाम् सुलभोऽथ किम् द्विधम् यदङ्गदाम्ना नियतः पुरारुदः मुखनुरगौणी समसमयसमुद्भवश्च भक्तगिरः कुम्भे च सम्भवस्ते पिशुनयति परे सताम् वरद नरसिंहतनुरगौणी समसमयसमुद्भवश्च भक्तगिरः कुम्भे च सम्भवस्ते पिशुनयति परे सताम् वरद त्रयीमयदवानलदश्यमानाम् मुह्यन्तमन्तमवयन्तमनन्तनैव पातुम् प्रजातुमुपजातु मनीषमीष हस्तीशदुष्ट्यमृतवृष्टिभिराभजेथ विदिशासु दशासु चाहो वन्ध्यैर्मनोरथशते युगवत् विकृष्टः उत्पादयोरनुदितः स्पृह एष सोऽहम् न स्वस्ति हस्तिगिरिनाथ निशामयामि हैभयोऽस्म्यविनयोऽस्मि यतस्त्वदङ्घ्रौ नित्साहमलब्धवति चेतसि दुर्विनीते दुष्कर्म वर्म परिकर्मित एष सोऽहम् अग्रे वरप्रद तव प्रलपामि किञ्चित् अव्याधिराधिरवितुष्टिरनिष्टयोः गः स्वाभीष्टभञ्जनममनुषकरो निकर्षः ग्रन्थन्ति सन्ततमिमानि मनोमदीयम् हस्ते जनत्वदभिलाषणिति प्रहानिः मानमदरागविलोभमोहाद्याजानभूमिरहमत्र भवे निमज्जन् निर्द्वन्द्वनित्य निरवद्य महागुणम् त्वाम् हस्ते सकस्वयितुमीक्षितुमीप्सितुम् वा उपादय कथममीमै संस्थिते स्युः इत्यप्रतिक्रिय निरर्थकचिन्तनेन भूयेन तु स्वयमहम् भवितास्मि कीदृक् इत्यस्ति हस्तिगिरिनाथ विमर्शलेशः अचलम् बहुलदुःखमनर्थ हेतुः अल्पीय इत्यपि विमृष्टिषु दृष्टदोषम् दुर्वासना दृढिमतः सुखमिन्द्रियोत्थम् हातुम् न मे मतिरलम् वरदाधिराज नो च विहिता करणैर्निषिद्ध संसेवने स्वदपचार शतेन सह्यैः भक्ता कसामपि सते भवताप्यकन्यैः हस्ते सवाक्मनमनोजनितैर्हतोऽस्मि श्री मम स्वरसप्रसक्तम् प्रचोरयन्नयमहम् किल छस्कलप्राक् उम्मानकेन इति मामभिमन्यते स्म हस्ते सुसंशमयनस्तमिमम् विवादम् मे विधिः वादिपदम् च किञ्च स्वात्मानुभूतिरिति या किल भुक्तिरुक्ता मुक्तिरुक्ता
सर्वं तदोष जलदोषमहं चुषेय हस्त्यद्रिनाथ तव दास्य महारसज्ञः विषेचरं व्रजं व्याकुले जनन मरण नक्र चक्रास्पदे अगति शरणो भवाद्दौलिथं वरद शरणमित्यहं त्वां वृणे सुदुष्कृतरः शुभगुणलबले च देशातिगः अशुभगुणपरसहस्रावृतः वरदमृदयं गतिं त्वां वृणे वाग्यं योजिता भवति बटसा विधि पूर्विका इति यदि दयनीयतामय्यहो वरद तव भवेत् ततः प्राणिनि विनिरवधिकृतेषु चागस्वः मतिरनुशयिनी यदि स्यात् ततः वरदहितयसेन संसेमहे निरनुशयधिजो हताहै वयम् शरणवरणवागियं याद्य मे वरद तदधिकं न किञ्चन् मम सुलभमभिमतार्थदं साधनं तदयमवसरोदयायास्तव देविषयिणे स्पृहा भूयसे तव तु चरणयोर्न साल्पापि मे वरदनु वरदस्तवैव त्वयं तदुत यदुत तव पदस्पृहा जन्म मे श्रीमतिरस्मदुज्जीवने वरद तव खलु प्रसादादृते शरणमिति वचोऽपि मे नोदीयात् त्वमसि मयि ततः प्रसादोन्मुखः वस्तु वाञ्छाम्यहम् तव चरणलभाविरोधस्ततः यदि न भवति तच्च देहि प्रभो झटिति वितरपादमेवान्यथ अपि हन्त दुर्वासना शतविवशतया यदभ्यर्थये अदतुलदय सार्वसर्वप्रद प्रवितरवरद क्षमाम्भो निधे मित्र तथापि वा यद्यथा मितरसि वरद प्रभो त्वं हि मे तदनुभव न मे वयुक्तं तु मे त्वयि निहित भरोऽस्मि सोऽहं यतः मानसि योऽसि यद्गुणः करीहि सजादृक् विभवो यदिङ्गितः तथाविदं त्वामपि भक्तिदुर्ग्रहम् प्रपत्तिवाचैव निरीक्षितं वृणे हे दयालो वरद क्षमानिधे विशेषतो विश्वजनीन विश्वदा कृतज्ञ सर्वज्ञ समग्र शक्तिके प्रसह्य मां प्राप यदास्यमेव ते हे दयालो वरद क्षमानिधे विशेषतो विश्वजनीन विश्वदा कृतज्ञ सर्वज्ञ समग्र शक्तिके प्रसह्य मां प्राप यदास्यमेव ते चरिते स्ववेदनात् भजन्ति ये त्वां त्वयि भक्तितोऽथवाशामपि तावकीदय तथा त्वकृत्वैव तु मे बलं मतम् भक्तोऽप्यगुणोऽपि निष्क्रियः निरुद्यमो निष्कृत दुष्कृतो न च लभेजपादौ वरदस्फुटास्ततः क्षमादयाद्यास्तव मङ्गला गुणाः विभ्रमणैरभिभ्रुवोः मितामृतेः इङ्गितमङ्गलैरपि प्रचोदितस्ते वरद प्रहृष्टधी कदा विधास्य वरिवस्यनं तव विश्वेन्द्रियकर्षकर्षणेः मनःस्थले नित्यनिघात निश्चलाः सुधा सखीर्हस्तिपते सुशीतलाः गिरश्वस्य शृणुयामतावकीः अशेषाखिलकालयोगिनीषु अहं त्ववस्था सुखिला स्वनन्यधेः अशेषदास्त्यैकरतिस्तदाचरन् करेशवर्ते सुधा तुदन्तिके जनम् हन्त कदाभिषेक्ष्यति उदक्षिणद्योर्वरदश्रमापः कृत्रिम प्रेमरस प्रवाह च विसृत्वरे वीक्षण वीचि सन्ततिः सर्वेऽपि तदातन त्ववत् नवीभव प्रेमरस प्रवाहया निषेवितं त्वां सततोत्कजा श्रिय करीश पश्येम परश्वतं समाः सर्वेऽपि तदातन त्ववत् नवीभव प्रेमरस प्रवाहया निषेवितं त्वां सततोत्कजा श्रिय करीश पश्येम परश्वतं समाः साधु सनन्दनादिभिः सुदुर्लभं भक्तजनेन दुर्लभम् अचिन्त्यमत्यद्भुतमप्रतर्कणम् वरप्रदत्तत्वतमाप्नुयाम् कथम् साधु सनन्दनादिभिः सुदुर्लभम् भक्तजनैरदुर्लभम्
अचिन्त्यमत्यद्भुतम प्रदर्गणम वरप्रदत्वपदमाप्नुयाम कथम चांघ्रिचरणोऽस्मि फुलप्रदीपः वासीत् स्वजामुन मुने सजनाथ वंश्यः वंश्यः पराङ्कुश मुने सचसोऽपि देव्याः दासस्तवेति वरदास्मि तवे क्षणीयः चांघ्रिचरणोऽस्मि फुलप्रदीपः वासीत् स्वजामुन मुने सजनाथ वंश्यः वंश्यः पराङ्कुश मुने सचसोऽपि देव्याः दासस्तवेति वरदास्मि तवे क्षणीयः विश्वामित्रकुलोद्भूतम् वरदार्यमहम् भजे सिंहाय कविवाहदिनाम् वेदान्ताचार्य विद्याय वेङ्कटेशाय मङ्गलम् सर्वान्तारे सिंहाय कविवादिनाम् वेदान्ताचार्य विद्याय वेङ्कटेशाय मङ्गलम् श्रोणायामवतीर्णाय सूरजे विश्वामित्रान्वजायास्तु वेङ्कटेशाय मङ्गलम् अनन्तसूरिः पुण्डरीकाक्षयज्वलः पौत्रो यस्तनयस्तोतारम्भायस्तस्य मङ्गलम् अवतारोऽयम् तद्घण्टाम् शोथवा भवेत् यतीन्द्राम् शोथवेत्येवम् वितर्क्यायास्तु मङ्गलम् शिकारः पन्थानमात्मना दर्शितम् पुनः उद्धर्तुमागतो नूनमित्युक्तायास्तु मङ्गलम् अल्ये वरदार्यस्य प्राचार्यस्य पराम् दयाम् वाप्यवृद्धिङ्गमितस्तस्मै योग्याय मङ्गलम् कार्यादात्रेजान् मातुलात् सकलाः कलाः अवाप्विंशत्यब्दायस्तस्मै प्राज्ञाय मङ्गलम् प्रकाशिका भूमौ येन हतो परिरक्षिता प्रवर्तिता च पात्रेषु तस्मै श्रेष्ठाय मङ्गलम् स्वामिनीभिर्बह्वीभिर्कृतिभिर्जनान् यस्तमुज्जीभयामासुरस्मै सेव्याय मङ्गलम् पूजासुमुखो वैष्णवे जने त्रयणीयदशाम् प्राप्तस्तस्मै भव्याय मङ्गलम् त्वमया सर्वम् शास्त्रमग्राहिणान्यतः तस्मै वेङ्कटनाथाय मम नाथाय मङ्गलम् ब्रह्मोपदेष्ट्रे मे गुरवे दैवताय च प्राप्याय प्रापकायास्तु वेङ्कटेशाय मङ्गलम् ब्रह्मोपदेष्ट्रे मे गुरवे दैवताय च प्राप्याय प्रापकायास्तु वेङ्कटेशाय मङ्गलम् वरदार्येण वेदान्ताचार्यमङ्गलम् आशास्तेन दिनम् सोऽपि भवेन्मङ्गलभाजनम् वरदार्येण वेदान्ताचार्यमङ्गलम् आशास्तेन दिनम् सोऽपि भवेन्मङ्गलभाजनम् श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः श्रीरङ्गद्विरदवृषाद्रिपुष्पेषु स्थानेषु स्थिरविभवा भवत्सपर्या आकल्पम् भूयस्या भवदनुकम्पयैव भूयात्।